ब्राह्मणेभ्यः शुभं भवतु आङ्गिरसभारस्पतिभारतीयवस्तुसूत्रं शाखाध्यैः श्रीपुण्यश्रमः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यमानमस्य अमेध्यम् अपपाप्मानै यजमानस्य हन्तु शिवानः सन्तु प्रतिदश्चतस्रः प्रतिदश्चतस्रः शन्नो माता पृथिवीतोकसाता शन्नो देवीरभिष्टये आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः वैश्वानरस्य रूपं पृथिव्यां परिसृसा स्योनमाविशन्तु नः यदिदं दिवो यजतः पृथिव्याः संजज्ञाने रोतसे सम्बभूवतुः ऊषान् कृष्णमवतु कृष्णमूषाः इहोभयोर्यज्ञियमागमिष्ठाः ऊतीः कुर्वाणो यत्पृथिवीमचरः गुहाकारमाखुरूपं प्रतीत्य तत्यन्यक्तमिह संभरन्तः शतञ्जीवेम शरदः सवीराः ऊर्जं पृथिव्यारसमाभरन्तः शतञ्जीवेम शरदः पुरुचीः अम्ब्रेभिर्निविक्तं गुहासो श्रोत्रन्तौर्व्यपधिरा भवामः प्रजापतिसृष्टानां प्रजानां क्षुदोपहत्येषु वितन्नो अस्तु उपप्रभिन्नमिषमूर्जं प्रजाभ्यः सूदङ्ग्रहेभ्यो रसमाभरामि यस्य रूपं बिभ्रति मामविन्दत् गुहा प्रविष्टा गुंसरिडस्य मध्ये तस्येदं विहतमाभरन्तः संवट्कारमस्यां विधेम यत्पर्यपश्यच्छरिडस्य मध्ये उर्वेमपश्यज्जगतः प्रतिष्ठां तत्पुष्करस्यायतनाधिजातं पर्णं पृथिव्याः पृथनगुं हरामि याभिरदृगुं हज्जगतः प्रतिष्ठां उर्वेमिमां विश्वजनस्य भर्त्रीं तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रदासु तत्सम्भरन्नुत्तर त्रतो निदाय अतिप्रगच्छन्दुरिदिन्दरेयम् अश्वरूपं कृत्वा गतश्वत्थे तिष्ठा संवत्सरं देवेभ्यो निलाय तत्तेऽन्यक्तमिह संभरन्तः शतञ्जीवेम शरदः सवीराः ऊर्जः पृथिव्या अध्युत्थितोऽसि वनस्पते शतवलुषो अविरोह त्वया वयमिषमोर्जं वदन्तः रागस्पोषेण समिषामदेम गायत्र्या ह्रियमाणस्य गत्ते पर्णमपतत्रितीगस्येति बोधि सोऽयं पर्णः सोमपर्णाद्धिजातः ततो हरामि सोमपीठस्यावरुद्ध्यै देवानां ब्रह्मवादं वदताङ्गिते उपाशनो सुश्रवा वै श्रुतोऽसि ततो मामाविशतु ब्रह्मवर्चसं तत्सम्बरग्स्तदवरुन्धीग साक्षात् यया ते सृष्टस्याग्नेः हेतिमशमगत् प्रजापतिः तामिमामप्रदाहाय शमेगुं शान्त्यै हराम्यहं यत्ते सृष्टस्य गतः विकङ्कतम्भा आर्च्छज्जातवेदः तया भासा संमितः वृन्नो लोकमनुप्रभाहि यत्ते तान्तस्य कृतिगमाच्छिन्नं जातवेदः मरुतोद्भिस्तमगित्वा एतत्तेतदशने संभरामि सात्मा अग्ने सकृतको भवेह चित्रिकातश्वत्थात् संवृता बृहत्यः शरीरमभिसग्स्कृतास्था प्रजापतिना यज्ञमुखेन संमिताः तिस्रस्त्रिवृद्भिर्मिथुनाः प्रदात्यै अश्वत्थाद्धव्यवाहाद्धिजाताम् अग्नेस्तनूं यज्ञियाकुं संभरामि शान्तयोनिगुं शमे गर्भम् अग्नये प्रजनयितवे यो अश्वत्थश्च मे गर्भः आरुरोहत्वे स च तन्ते हरामि ब्रह्मणा यज्ञियैः केतुभिः सह यन्त्वा समभरं जातवेदः यथा शरीरं भूते शून्यक्तं स संभृतश्चेद् शिवः प्रजाभ्यः वृन्नो लोकमनुनेषु विद्वान् प्रवेधसे कवये मेध्याय वचो वन्दारुवृषभाय वृष्णे यतो भयमभयं तन्नो अस्तु अवदेवान् गजेहेड्यान् समिधाग्निन्दुवस्यता घृतैर्बोधयतातिथिम् आस्मिन् हव्याजुहोतना उपत्वाग्ने हविष्मतीः घृताचीर्यन्तु हरिगता जुषस्व समिधो मम तन्त्वा समिद्भिरङ्गिरः घृतेन वर्धयामसि बृहच्छोचायविष्ट्या समिध्यमानः प्रथमोऽनुधर्मः समक्तुभिरज्यते विश्ववारः शोचिष्केशो घृतनिर्निक्पावकः
शोचिष्केशो घृतनिर्निक्पावकः सुजग्नो अग्निर्यजथाय देवान् घृतप्रतीको घृतयोनिरग्निः घृतैः समिद्धो घृतमस्यान्नं घृतपृषस्त्वा सरितो वहन्ति घृतं पिबन्थु यदा यक्षिदेवान् आयुर्दाग्ने हविषो जुषाणः घृतप्रतीको घृतयोनिरेधि घृतं पीत्वा मधुचारुकव्यं पितेव पुत्रमभिरक्षतादिमं त्वामग्ने समिधानय्यविष्ठा देवादूतं चक्रिरे हव्यवाहं रुद्रगसङ्घृतयो निमाहुतं त्वेषं चक्षुर्दधिरे चोदयन्वती त्वामग्ने प्रतिपाहुतं घृतेन सुम्नागवः सुषमिधा समेधिरे सवावृधानवोषधिभिरुक्षितः रुद्रजागुंसि पार्थिवा वितिष्ठते घृतप्रतीकं वरदस्य धूरुषदम् अग्निं मित्रं न समिधा न रिञ्जते इन्धानो अक्रो विदतेषु दीद्यते शुक्रवर्णामधुनो यगुंसते धियम् शुक्रवर्णामधुनो यगुंसते धियं प्रजाग्ने संवासया आशाश्च पशुभिः सह राष्ट्राण्यस्माधेहि यान्यासन्स्थवितुः सवे मही विश्वत्नी सदने ऋतस्य अर्वाची एकन्धरुणेरगीणाम् अन्तर्वत्नी जन्यं जातवेदसम् अध्वराणाञ्जनगथः पुरोगाम् आरोहतं दशतकुं शक्वरेर्मम आरोहतं दशथकुं शक्वरे आरोहतं दशतकुं शक्वरेर्मम ऋतेनाज्ञाघुषा वर्चसा सह जोग्जीवन्त उत्तरामुत्तराकुं समां दर्शमहं पूर्णमासं यज्ञं यथा गजैः ऋत्वियवती स्थो अग्निरेतसौ गर्भं ददातान्ते वा महं दधे तत्सत्यं यद्वीरं बिभृतः वीरं जनयिष्यथः ते मत्प्रातः प्रतिनिष्येथे ते मा प्रजाते प्रजनयिष्यथः प्रजया पशुभिर्ब्रह्मवर्तसे न सुवर्गे लोके अनृतात् सत्यमुपैमि मानुषाद्दैवीमुपैमि देवीं वाचं यच्छामि शल्कैरग्निमिन्धानः भो लोकोसने महं भयोर्लोकयोरुद्ध्वा अतिमृत्युन्तराम्यहं जातवेदो भुवनस्य रेतः यासिञ्च तपसो गज्जनिष्यते अग्निमश्वत्था ददि हव्यवाहं शमे गर्भाज्जनयनयो मयो भूः अयन्ते योनिर्ऋत्विजः यतो जातो अरोचथाः तञ्जानन्नग्नारोह अथा नो वर्धयारयिम् अपेतवीतविचदर्पतातः ये त्रस्थपुराणा ये च नूतनाः अदादिदं यमोऽवसानं पृथिव्याः अक्रन्निमं पितरो लोकमस्मै अग्नेर्भस्मास्यग्नेः पुरीशमसि संज्ञानमसि कामधरणं मयिते कामधरणं भूयात् संवत्सृजामि हृदयानि सकुं सृष्टं मनो अस्तु वः सकुं सृष्टः प्राणो अस्तु वः संयावः प्रियास्तनुवः संप्रिया हृदयानि वः आत्मा वो अस्तु संप्रियः संप्रियास्तनुवो मम कल्पेतान्द्या वा पृथिवी कल्पन्तामाप ओषधीः कल्पन्तामग्नजः पृथक् मम ज्येष्ठ्यागसंवृताः ये समनसः तराद्या वा पृथिवी वासन्तिका वृतु अभिकल्पमानाः इन्द्रमिव देवा अभिसंविशन्तु दिवस्त्वा वीर्येण पृथिव्यै महिम्ना अन्तरिक्षस्य पोषेण सर्वपशुमा दधे अजीजनन्नमृतं मर्त्यासः अश्रेमाणं तरणिं बीडुजम्भं यशस्विसारो अग्रुवः समीचीः पुमागुं सञ्जातमभिसगुं प्रभन्तां प्रजापतेस्त्वा प्राणेनाभिप्राणिमि पोष्णः पोषेण मह्यं दीर्घायुत्वाय शतशारदाय शतकुं शरद्भ्यागुषे वर्चसे जीवाद्वै पुण्याय अहं त्वदस्मि वदसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममैव सन्वः हव्यान्यग्ने पुत्रः पित्रे लोककृज्जातवेदः प्राणे त्वामृतमा दधामि अन्नादमन्नाद्याय गोप्तारङ्गुप्त्ये सुगारः पत्योऽपि दहन्नरातीः उषसश्रेयसे श्रेयसेर्दृहृद अग्ने सपत्नाकुम् अपबाधमानः रागस्पोषमिषमूर्धमस्मासुधेः इमामुपतिष्ठन्तु राजः आभिप्रजाभिरिह संवशेय यो इडातिष्ठतु विश्वरूपी मध्ये वसोर्दीदिः जातवेदः ओजसे बलायत्वोद्यच्छे वृषणे शुष्मायागुषे वर्चसे सपत्नतोरसि वृत्रतुः यस्ते देवेषु महिमासु वर्गः यस्तात्मा पशुषु प्रविष्टः पुष्टिर्याते मनुष्येषु पप्रथे
तया नो अग्ने दुषमाणयैः प्राचीमनुप्रतिशं प्रेहि विद्वान् अग्नेरग्ने पुरो अग्निर्भवेः विश्वा आशादीद्या नो विभागे ऊर्जन्नो देहि द्विपदे चतुष्पदे अन्वग्निरुषुदामग्रमख्यत अन्वहानि प्रथमो जात यस्ता आत्मा पशुषु प्रविष्टः पुष्टिर्याते मनुष्येषु पप्रथे तया नो अग्ने दुषमाणयैः प्राचीमनुप्रतिशं दिवः पृथिव्याः पर्यन्तरिक्षात् वातात् पशुभ्यो अध्योषधेभ्यः यत्र यत्र जातवेदः सम्बभूता तया नो अग्ने दुषमाणयैः प्राचीमनुप्रतिशं प्रेहि विद्वान् अग्नेरग्ने पुरो अग्निर्भवेः विश्वा आशादीद्या नो विभागे ऊर्जन्नो देहि द्विपदे चतुष्पदे अन्वग्निरुषुदामग्रमख्यत अन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रातिरश्मीन् अनुद्यावा पृथिवी आतताना विक्रमस्व महागुमसि वेदिषन्मानुषेभ्यः त्रिषु लोकेषु जागृहि यदिदं दिवोगजुदः पृथिव्याः संविधाने रोदसी सम्बभूवतुः तयोः पृष्ठेऽसि दृजातवेदाः शम्भोः प्रजाभ्यस्तनुवे स्योनः प्राणन्तामृत आदधामि अन्नादमन्नाद्याय गोप्तारङ्गुप्त्ये यत्ते शुक्रं वर्चः शुक्रातनोः शुक्रं ज्योतिरजस्रं तेन मे दीधिहिते नत्वा दधे अग्निनाग्ने ब्रह्मणा आनशे व्यानशे सर्वमाजुर्व्यानशे नर्यप्रजां मे गोपाय अमृतत्वागजीवसे जाताञ्जनिष्यमाणाञ्च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रसमन्नमिहागुषे अदब्धायोषी जतनो अविशन्नः पितुं कृणो शग्गस्य पशून्मे गोपाय द्विपादो ये चतुष्पदः अष्टाशपाश्च य इहाग्ने ये चैकशपा आशुकाः सप्रथसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् अहे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः ऋचः सामानिगजोगुंषि साखि श्रीरमृता सतां चतुष्शिखण्डायुवतिः सुपेशाः घृतप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यं धुक्ष्वगजमानाय कामान् यैव सन्तत्र सतो वो अग्नयः प्राणेन वाचा मनसा बिभर्मि तिरोमासन्तमायुर्मा प्रहासीत् ज्योतिषा वो वैश्वानरेणोपतिष्ठे पञ्चधाग्नीन् व्यक्रामत् विराट् सृष्टा प्रजापतेः ऊर्ध्वारोहद्रोहिणी योनिरग्नेः प्रतिष्ठितिः न वैतान्यहानि भवन्ति न वैषु वर्गालोकाः यतेतान्यहान्युपगन्ति न वस्वेव तत्सु वर्गेषु लोकेषु सत्रिणः प्रतितिष्ठन्तो गन्ति अग्निष्टोमाः परस्सामानः कार्या इत्याकुः अग्निष्टोमसंहितस्सु वर्गो लोक इति द्वादशाग्निष्टोमस्य स्तोत्राणि द्वादशमासाः संवत्सरः तत्तन्न सूक्ष्यम् एव सप्तदशाः परस्सामानः कार्याः पशवो वा उक्थानि पशूनामवरुद्धि विश्वजदभिजितावग्निष्टोमौ उक्थ्याः सप्तदशाः परस्सामानः ते सग्गस्तुता विराजमभिसम्पद्यन्ते द्वे चर्चावतिरिच्येते एकया गौरतिरिक्तः एकयायुरूनः सुवर्गो वै लोको ज्योतिः ऊर्विराट् सुवर्गमेव तेन लोकमभिजयन्ति यत्परकुं राथन्तरं तत्प्रथमेऽहं कार्यं बृहद्वितीये वैरूपं तृतीये वैराजं चतुर्थे शाक्वरं पञ्चमे रैवतकुं षष्ठे चतुपृष्ठेभ्यो नगन्ति सन्तनयेते ग्रहा गृह्यन्ते अतिग्राह्याः परस्सामसो इमानेवैतैर्लोकान् सन्तन्वन्ति मिथुना एव ते ग्रहा गृह्यन्ते अतिग्राह्याः परस्सामसो मिथुनमेव तैर्यजमाना अवरुन्धते बृहत्पृष्ठं भवति बृहद्वैषु वर्गो लोकः बृहदैव सुवर्गल्लोकयन्ति त्रिगस्त्रिपुंशनामसामा माध्यन्दिने अपमाने भवति त्रिगस्त्रिपुंशद्वै देवता एवावरुन्धते एवा इतः पराञ्चकुं संवत्सरमुपगन्ति एवा इतः पराञ्चकुं संवत्सरमुपगन्ति न हैनन्ते स्वस्ति समश्नुवते अथ ये मुतोर्वाञ्चमुपगन्ति ते हैनग्स्वस्ति समश्नुवते एतद्वा अमुतोर्वाञ्चमुपगन्ति यदेवं यो ह खलु वाव प्रजापतिः स वो वेवेन्द्रः तरुदेवेभ्यो नगन्ति सन्ततिर्वा एते ग्रहाः यत्परस्सामानः विषुवान्दिवा कीर्त्यं यथा शालायै पक्षसि एवगुं संवत्सरस्य पक्षसि यदेतेन गृह्येरन् विषूची संवत्सरस्य
संवत्सरस्य पक्षसि विवस्सृगुंसे जाताम् आर्तिमार्च्छेजुः यदेते गृह्यन्ते यथा शालायै पक्षसे मध्यमं वपुंसमभिषमागच्छति एवं संवत्सरस्य पक्षसे दिवा कीर्त्यमभिसन्तन्वन्ति नार्तिमार्च्छन्ति एकविपुंशमहर्भवति शुक्राग्राग्रहा गृह्यन्ते प्रत्यत्तब्धे सगत्वाय सौर्य एचदः पशुरा लभ्यते सौर्योतिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ति अथो अह्न एवैष परिह्यते सप्तेतदहरतिग्राह्या गृह्यन्ते सप्तवैशीर्षण्याः प्राणाः असावादित्यशिरः प्रदानां शीर्षन्नेव प्रदानां प्राणान् दधाति तस्मात् सप्तशीर्षन् प्राणाः इन्द्रो वृत्रगुं हत्वा सुरान् पराभाव्य स इमान् लोकान् अभ्यजगत् तस्यासो लोको नभिजित आसीत् तं विश्वकर्मा भूत्वा अभ्यजगत् यद्वैश्वकर्मणो गृह्यते सुवर्गस्य लोकस्याभिजित्यै प्रवा एतेऽस्मान् लोकाच्यवन्ते एवैश्वकर्मणं गृह्णते आदित्यश्वो गृह्यते इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति अन्योन्यो गृह्यते विश्वान्येवान्येन कर्माणि कुर्वाणागन्ति अस्यामन्येन प्रतितिष्ठन्ति तावापरार्धात् संवत्सरस्यान्योन्यो गृह्यते तावुभूजः महाव्रते गृह्यते यज्ञस्यैवान्तं गत्वा उभयोर्लोकयोः प्रतितिष्ठन्ति अर्क्यमुख्यं भवति अन्नाद्यस्यावरुद्धिः अर्क्यमुख्यं भवति अर्क्यमुख्यं भवति अर्क्यमुख्यं भवति अन्नाद्यस्यावरुद्धिः एकविपुंश एष भवति एतेन वै देवा एकविपुंशेन आदित्यमितमुत्तमगुं सुवर्गल्लोकमारोहयन् स वा एष इत एकविपुंशः तस्य दशावस्तादहानि दशपरस्तात् स वा एष विराज्युभगतः प्रतिष्ठितः विराजिः वा एष उभगतः प्रतिष्ठितः तस्मादन्तरे मो लोको यन् सर्वेषु सुवर्गेषु लोकेष्वभितपन्नेति देवा वा आदित्यस्य सुवर्गस्य लोकस्य पराचोदिपादादभिभयुः तञ्छन्दोभिरदृगं हन्धृत्यै देवा वा आदित्यस्य सुवर्गस्य लोकस्य अवाचोवपादादभिभयुः तं पञ्चभिरश्मिभिरुदवयन् तस्मादेकविपुंशे हन्पञ्चदिवाकीर्त्यानि क्रियन्ते रश्मयो वै दिवाकीर्त्यानि तेगायत्रेषु उत्तरयोः पवमानयोः महादिवाकीर्तिगुं होतुः पृष्ठं विकर्णं ब्रह्मसामं भासोऽग्निष्टोमः अथैतानि पराणि परैर्वै देवा आदित्यगुं सुवर्गल्लोकमपारयन् यदपारयन् तत्पराणां परत्वं पारयन्तेनं पराणि य एवं वेद अथैतानि स्पराणि स्परैर्वै देवा आदित्यगुं सुवर्गल्लोकमस्पारयन् यदस्पारयन् तत्स्पराणागस्परत्वं स्पारयन्तेनग्स्पराणि य एवं वेद अप्रतिष्ठां वा एते गच्छन्ति एषाकुं संवत्सरेणाप्त्यथा एकादशिन्याप्यते वैष्णवं वा मनमालभन्ते यज्ञो वै विष्णुः यज्ञमेवालभन्ते प्रतिष्ठित्यै ऐन्द्राग्निमालभन्ते देवता ऐन्द्राग्निमालभन्ते इन्द्राग्नि वै देवानामयातयामानौ ये एव देवते अयातयाम्नि ते एवालभन्ते वैश्वदेवमालभन्ते देवता एवावरुन्धते द्यावा पृथिव्यान्धेलुमालभन्ते द्यावा पृथिव्योरेव प्रतितिष्ठन्ति वायव्यं वत्समालभन्ते वाजुरेवेभ्यो गथागतना देवता अवरुन्धे यदेते वैश्वदेवमालभन्ते देवता एवावरुन्धते द्यावा पृथिव्यान्धेलुमालभन्ते द्यावा पृथिव्योरेव प्रतितिष्ठन्ति वायव्यं वत्समालभन्ते वाजुरेवेभ्यो गतागतना देवता अवरुन्धे इयं वा
आदित्यामिं वशामालभन्ते इयं वादितिः अस्यामेव प्रतिष्ठन्ति मैत्रा वरुणीमालभन्ते मित्रेणैव यज्ञस्य स्विष्टकुं शमयन्ति वरुणेन दृष्टं प्राजापत्यन्तो परं महाव्रत आलभन्ते प्राजापत्योऽधिग्राह्यो गृह्यते आहारेव रूपेण समर्थयन्ति अथो अह्न एवैष बलिर्ह्रियते आग्नेयमालभन्ते प्रतिप्रज्ञात्यै अजपेत्वान् वा एते पूर्वैर्मासैरवरुन्धे यदेते गव्याः पशव आलभ्यन्ते उभयेषां पशूनामवरुद्धि यजतिरिक्तामेकादशिनीमालभेरन् अप्रियं भ्रातृव्यमभ्यतिरिच्येत यद्वौ पशो समस्येयोः कनीयायुः कुर्वीरन् यदेते ब्राह्मणवन्तः पशव आलभ्यन्ते नाप्रियं भ्रातृव्यमभ्यतिरिच्यते न कनीयायुः कुर्वते प्रजापतिः प्रजा सृष्ट्वा वृत्तोषयत् तन्देवा भूतानाकुम्भ्रसन्तेजः संहृत्य तेनैनमभिषज्यन् महानववर्तीति तन्महाव्रतस्य महाव्रतत्वं महद्व्रतमिति तन्महाव्रतस्य महाव्रतत्वं महतो व्रतमिति तन्महाव्रतस्य महाव्रतत्वं पञ्चविंशस्तोमो भवति चतुर्विंशत्यर्धमासः संवत्सरः यद्वा एतस्मिन् संवत्सरे दिप्राजागता तदन्नं पञ्चविंशमभवत् मध्यतः क्रियते मध्यतो ह्यन्नमशितं धिनोति अथो मध्यत एव प्रजानामुद्धीयते अथ यद्वा इदमन्त्यतः क्रियते तस्मादुदन्ते प्रजा समेधन्ते अन्त्यतः क्रियते प्रजननायैव त्रिवृच्छिरो भवति त्रेधा विहितगुंहिशिरः रोमच्छवीरस्ति पराजा स्तुवन्ति तस्मात् तच्छदृगेव न मेध्यतोऽनुमेद्यति न गृह्यतोऽनुगृह्यति पञ्चदशोऽन्यः पक्षो भवति सप्तदशोऽन्यः तस्माद्दियागस्यन्यतरमर्धमभिवर्यावर्तन्ते अन्यतरतो हि तद्गरीयः क्रियते पञ्चविंश आत्मा भवति पञ्चविंश आत्मा भवति तस्मान्मध्यतः पशवो वरिष्ठाः एकविंशं पुच्छं द्विपदा स्तुवन्ति प्रतिष्ठित्यै सर्वेण सह स्तुवन्ति सर्वेण ह्यात्मनात्मन्वी सहोत्पतन्ति एकैकामुच्छिगुंशन्ति आत्मन्नह्यङ्गानि बद्धानि न वा एतेन सर्वः पुरुषः यजितयितो लोमानिदितो नखान् यजितयितो लोमानिदितो नखान् परिमादः ह्रियन्ते तान्येव तेन प्रत्युप्यन्ते औदुम्बरस्तल्पो भवति ऊर्ध्वा अन्नमुदुम्बरः ऊर्ज एवान्नाद्यस्यावरुद्धि यस्य तल्पसद्यमनभिजितज्ञ स्यात् स देवानाकुं साम्यक्षे तल्पसद्यं मा पराजेषेत तल्पसद्यमभिजगाने च तल्पमारुह्योद्गायेत् तल्पसद्यमेवाभिजगति यस्य तल्पसद्यमभिजितज्ञ स्यात् स देवानाकुं साम्यक्षे तल्पसद्यं मा पराजेषे च तल्पमारुह्योद्गायेत् न सद्यतल्पं पराजयते यस्य तल्पसद्यं विजितज्ञ स्यात् स देवानाकुं साम्यक्षे तल्पसद्यं मा पराजेषे च तल्पमारुह्योद्गायेत् न तल्पसद्यं पराजयते प्लेङ्ख्यशकुंसति महो वै प्लेङ्कः महस एवान्नाद्यस्यावरुद्धि देवासुराः संयत्ताः आसन् तादित्ये व्यागच्छन्ता तन्देवाः समजगन् ब्राह्मणश्च शूद्रश्च धर्मकर्ते व्यागच्छेते दैव्यो वै वरुणो ब्राह्मणः असुर्यशूद्रः मे राच्छुर्मेषुर्भूतमक्रण्यत्यन्नतरो ब्रूयात् इमौद्वासीकारिण इमे दुर्भूतमक्रण्यत्यन्नतरः यदेवैषाकुं सुकृतं याराधिः तदन्यतरोऽभिश्रीणाति यदेवैषां दुष्कृतं याराधिः तदन्यतरोपहन्ति ब्राह्मणः सञ्जगति अमुमेवादित्यं भ्रातृव्यस्य संविन्दन्ते उद्धन्यमान हरि ओम्।